सूचयन्तीं स्वरेकाभिः अनालेख्य सरस्वतीं अलेखनीय सौन्दर्याम् आश्रये शौरिपादुकाम् मणिमौळिनिघर्षणात् सुराणाम् वहसे काञ्चन पादुके विचित्रम् कमलापतिपादपद्मयोगात् अपरं लक्षणमाधिराज्यसारम् अभितो मणिपादुके स्फुरन्त्याः तव रेखा विततेस्तथा विधायाः मुरवैरिपदारविन्दरूढैः अनुकल्पायितमाधिराज्यचिह्नैः रेखया विनमतां दिवौकसां मौळिरत्नमकरी मुखोत्थया पादुके वगसि नूनमद्भुतम् शौरिपादपरिभोगलक्षणम् त्रिदशमकुटरत्नोल्लेखरेखापदेशात् परिणमयसि पुंसां पादुके मूर्तिलग्ना नरकमथन सेवा सम्पदं साधयित्री नियति विलिखितानां निष्कृतिं दुर्लिपीनां पदकमलतलान्तः संश्रितान्यातपत्रध्वजसरसिजमुख्यान्यैश्वरी लक्षणानि अवगमयसि शौरेः पादुके मादृशानाम् उपरि परिणतैः स्वैर्देवि रेखा विशेषैः स्नातः पदावनि चिरं परिभुज्य मुक्ता पादेन रङ्गनृपते शुभलक्षणेन रेखान्तरैर्नवनवैरुपशोभसे त्वं संस्कारचन्दन विलेपन पङ्कलग्नैः भक्त्या मुहुः प्रणमतां त्रिदशेश्वराणां कोटीरकोटिकषणादुपजायमानैः आभाति शौरिचरणादधिकानुभावा रेखाशतैस्तव पदावनि कापि रेखा पादावनि प्रतिपदं परमस्य पुंसः पादारविन्दपरिभोगविशेषयोग्या स्वाभाविकान् सुभगभक्तिविशेषदृश्यान् रेखात्मकान् वगसि पत्रलता विशेषान् रेखापदेश तत्स्वं प्रशमयितुं प्रलय विप्लवाशङ्कां वहसि मधुचित्पदावनि मन्ये निगमस्य मातृकालेख्यम् इति श्रीपादुकासहस्रे रेखापद्धतिः सप्तविंशी।